श्री केतु द्वादशनाम स्तोत्रम् अथ विनियोगः। ओम अस्य श्री केतु स्तोत्रस्य वामदेवऋषे अनुष्टुप् छन्दः। केतुर्देवता श्री केतु ग्रह प्रसाद सिद्ध्यर्थे पाठे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारदः सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतत्तनुत्तमम्। गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कंठश्च दशमो नरपीडकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूरा सर्वोपद्रवकारकाः सर्वकाले पीडयन्ति दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रम् केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतु प्रसीदति। कुलुत्थधान्यविलिख्येत षट्कोणं मण्डलं शुभम् पद्ममश्चादनं तत्र विलिख्येच्च विधानतः। नीलं घटं संस्थाप्य दिवाकरनिशाकरो केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायेत् केतुं वरप्रदम्। ब्रह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतोऽहङ्कारालवक्त्रस्य प्रतिमां वस्त्रसंयुता कुम्भादिभिश्च संयुक्तां चित्राधारे प्रदापयेत्। दानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयतो भूत्वा पूजयित्वा विधानतः। मूलमस्तोत्रशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत् इति श्रीकेतु द्वादशनाम स्तोत्रम् सम्पूर्णम्।